ఓం శ్రీ మహాలక్ష్మి అయిన శ్రీ మహాలక్ష్మి అష్టకం ఈ అష్టకాన్ని ఎవరైతే రోజుకు ఒకసారి పారాయణ చేస్తారో వారికి మహాపాపాలు నశించి ఆధ్యాత్మిక శుద్ధి లభిస్తుంది ఇక రెండుసార్లు పారాయణ చేస్తే అపారమైన ధనము ధాన్య సమృద్ధి కలుగుతుంది ఇక మూడు సార్లు పారాయణ చేస్తే అన్ని రకాల బాహ్య అంతర్గత శత్రువులు నశించి విజయాన్ని చేకూరుస్తుంది नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मिनमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मिनमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवि महालक्ष्मिनमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मिनमोस्तु ते आद्यन्तरहिते देवि आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मिनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ते महोदरे महापापहरे देवि महालक्ष्मिनमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मात महालक्ष्मिनमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्माता महालक्ष्मीनमोऽस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठेन् नित्यं महापापविनाशनं द्विकालं यः पठेन् नित्यं धनधान्यसमन्वितः त्रिकालं यः पठिन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यम् प्रसन्नवरदाशुभ इति श्रीमहालक्ष्म्याष्टकं सम्पूर्णम्